हरिः ॐ। वेङ्कटाद्रिसमं स्थानं ब्रह्माण्डे नास्ति किञ्चन। वेङ्कटेशसमो देवो न भूतो न भविष्यति। ॐ नमो वेङ्कटेशाय। శ్రీ తిరుమల తిరుపతి దేవస్థానం వారు కలియుగమందు విశేషమైనటువంటి गणानां त्वा गणपतिगुं हवामहे कविं कवीनामुपमश्रवस्तमम्। ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनः शृण्वन्नोतिभिः सीदसादनम्। मानः नो हिगुंसीत् हिगुंसीज्जनिता जनितायः यः पृथिव्याः यो वा दिवं दिवगुं सत्यधर्मा जजान सत्यधर्मेति सत्या धर्मा जजानेति जजान यश्च चापः अपश्चन्द्राः चन्द्रा बृहतीर्जजान जजान कस्मै कस्मै देवाय देवाय हविषा हविषा विधेम विधेमेति विधेम। अभ्यावर्तस्व पृथिवी अभ्यावर्तस्वेत्यभि आवर्तस्व पृथिवी यज्ञेन यज्ञेन पयसा पयसा सह सहेति सह वपान्ते ते अग्निः अग्निरिषितः इषितो वा अवसर्पतु सर्पत्विति सर्पतु। अग्ने यत् यत्ते ते शुक्रं शुक्रं यत् यच्चन्द्रं चन्द्रं यत् यत्भूतं भूतं यत् यद्यज्ञियं यज्ञियमिति यज्ञियं तद्देवेभ्यः देवेभ्यो भरामसि भरामसीति भरामसि। इषमूर्जम् ऊर्जमहम् अहमितः इत आददे दद ऋतस्य ऋतस्य धाम्नः धाम्नो अमृतस्य अमृतस्य योनेः योनेरिति योनेः। आनः नो गोषु गोषु विशतु विशत्वा औषधीषु ओषधीषु जहामि जहामि सेदिं सेदिमनिराम् अनिराममीवाम् अमीवामित्यमीवाः। अग्ने तव तव श्रवः श्रवो वयः वयो महि महि भ्राजन्ति भ्राजन्त्यर्चयः अर्चयो विभावसो विभावसो इति विभावसो। बृहद्भानो शवसा बृहद्भानो इति बृहद्भानो शवसा वाजम् वाजमुख्यम् उख्यं ददासि ददासि दाशुषे दाशुषे कवे कव इति कवे। इरज्यन्नग्ने अग्ने प्रथयस्व प्रथयस्व जन्तुभिः जन्तुभिरस्मे जन्तुभिरिति जन्तुभिः। अस्मे रायः अस्मे इत्यस्मे रायो अमर्त्य अमर्त्येत्यमर्त्य। सदर्शतस्य दर्शतस्य वपुषः। वपुषो विराजसि राजसि पृणक्षि सानसिगुं रयिमिति रयिम् ऊर्जो नपाज्जातवेदः जातवेदः सुषस्तिभिः जातवेद इति जातवेदः सुषस्तिभिर्मन्दस्व सुषस्तिभिरिति सुषस्तिभिः मन्दस्व धीतिभिः धीतिभिर्हितः धीतिभिरिति धीतिभिः हित इति हितः त्वे इषः त्वे इति त्वे इषः सन्दधुः दधुर्भूरिरेतसः भूरिरेतसश्चित्रोदयः भूरिरेतस इति भूरिरेतसः चित्रोदयो वामजाताः चित्रोदय इति चित्र उदयः वामजाता इति वामजाताः पावकवर्चाः शुक्रवर्चाः पावकवर्चा इति पावकवर्चाः शुक्रवर्चा अनूनवर्चाः शुक्रवर्चा इति शुक्रवर्चाः अनूनवर्चा उत् अनूनवर्चा इत्यनूनवर्चाः उदियर्षि इयर्षि भानुना भानुनेति भानुना पुत्रः पितरा विचरन् विचरन्नुप विचरन्निति विचरन् उपावसि अवस्युभे उभे पृणक्षि उभे इत्युभे पृणक्षि रोदसी रोदसी इति रोदसी ऋतावानं महिषम् ऋतावानमित्युत वानम् महिषम् विश्वदर्शनिम् विश्वदर्शनिमग्निम् विश्वदर्शनिमिति विश्वदर्शनिम् अग्निगुं सुम्नाय दधिरे पुरः पुरो जनाः जना इति जनाः श्रुत्कर्णगुं सप्रथस्तमम् श्रुत्कर्णमिति श्रुत्कर्णम् सप्रथस्तमम् त्वा सप्रथस्तममिति सप्रथः तमम् त्वा गिरा दैव्यम् मानुषा युगा युगेति युगा निष्कर्तारमध्वरस्य निष्कर्तारमिति निः कर्तारम् अध्वरस्य प्रचेतसम् प्रचेतसं प्रचेतसमिति प्राचेतसम् क्षयन्तगुं राधसे महे मह इति महे रातिं भृगूणामुषिजम् उषिजम् कविक्रतुम् पृणक्षि कविक्रतुमिति कविक्रतुम् पृणक्षि सानसिगुं रयिमिति रयिम् चितस्थ परिचितः ऊर्ध्वजितः परिचित इति परिचितः ऊर्ध्वजितश्रयध्वम् ऊर्ध्वजित इत्यूर्ध्वजितः श्रयध्वम् तया देवतयाङ्गिरस्वत् अङ्गिरस्वद्ध्रुवाः ध्रुवाः सीदतेति सीदता आप्यायस्व समेतु एतु ते विश्वतः सोम वृष्णियमिति वृष्णियम् भवा वाजस्य संगथ इति संगथे सन्ते ते पयागुंसि समू यन्तु वाजाः वृष्णियान्यभिमादिशाः अभिमादिशाः इत्यभिमादिशाः आप्यायमानो अमृताय आप्यायमान इत्याप्यायमानः अमृताय सोम दिवि। दिवि श्रवागुंसि श्रवागस्युत्तमानि उत्तमानि धिष्व उत्तमानीत्युत्तमानि धिष्वेति धिष्व अभ्यस्थात् अस्थाद्विश्वाः विश्वाः पृतनाः पृतना अरातीः अरातीस्तत् तदग्निः अग्निराह आहगत् तदु सोमः सोम आह आहेत्याह बृहस्पतिः सविता सविता तत् तन्मे माह आह पूषा पूषा माधात् अधात् सुकृतस्य सुकृतस्य लोके सुकृतस्येति सुकृतस्य लोक इति लोके यदक्रन्दः अक्रन्दः प्रथमम् प्रथमम् जायमानः जायमान उद्यन् उद्यन् समुद्रात् उद्यन्नित्युदयन् समुद्रादुत उत वा पुरीषात् पुरीषादिति पुरीषात् श्येनस्य पक्षा पक्षा हरिणस्य हरिणस्य बाहू बाहू उपस्तुतम् बाहू इति बाहू उपस्तुतम् जनिमा उपस्तुतमित्युपस्तुतम् जनिम तत् तत्ते ते अर्वन् अर्वन्नित्यर्वन् अपां पृष्ठम् पृष्ठमसि असि योनिः योनिरग्नेः अग्नेः समुद्रम् समुद्रमभितः अभितः पिन्वमानम् पिन्वमानमिति पिन्वमानम् वर्धमानम् महः मह आ च पुष्करम् पुष्करम् दिवः दिवो मात्रया मात्रया वरिणा वरिणा प्रथस्व प्रथस्वेति प्रथस्व ब्रह्म जज्ञानम् जज्ञानम् प्रथमम् प्रथमम् पुरस्तात् पुरस्ताद्वि विसीमतः सीमतः सुरुचः सुरुचो वेनः सुरुच इति सुरुचः वेण आवह आव इत्यावह स बुध्नियाः बुध्निया उपमाः उपमास्य उपमा इत्युपमाः अस्य विष्ठाः विष्ठाः सतः विष्ठा इति विष्ठाः सतश्च च योनिम् योनिमसतः असतश्च च विवः विव इति विवः हिरण्यगर्भः सम् हिरण्यगर्भ इति हिरण्यगर्भः समवर्तत अवर्तताग्रे अग्रे भूतस्य भूतस्य जातः जातः पतिः पतिरेकः एक आसीत् आसीदित्यासीत् सदाधार दाधार पृथिवीम् पृथिवीम् द्याम् द्यामुदा उतेमाम् इमाम् कस्मै कस्मै देवाय देवाय हविषा हविषा विधेम विधेमेति विधेम द्रप्सश्च स्कन्द च स्कन्द पृथिवीम् पृथिवीमनु अनुद्याम् द्यामिमम् इमम् च योनिम् योनिमसतः अनयः यश्च च पूर्वः पूर्व इति पूर्वः तृतीयं योनिम् योनिमनु अनुसञ्चरन्तम् सञ्चरन्तम् द्रप्सम्। सञ्चरन्तमिति संचरन्तम् द्रप्सञ्जुहोमि जुहोम्यनु अनुसप्त सप्तहोत्राः होत्रा इति होत्राः। नमो अस्तु अस्तु सर्पेभ्यः सर्पेभ्यो ये के च पृथिवीमनु अन्वित्यनु ये अन्तरिक्षे ये दिवि दिव्येभ्यः तेभ्यः सर्पेभ्यो नमः नम इति नमः। ये नः अदो रोचने रोचने दिवः दिवो ये वा सूर्यस्य रश्मिषु रश्मिष्विति रश्मिषु येषामप्सु अप्सु सदः अप्स्वित्यप्सु सदः कृतम् कृतम् तेभ्यः सर्पेभ्यो नमः नम इति नमः। या इषवो यातुधानानाम् यातुधानानां ये यातुधानानामिति यातुधानानाम् ये वा वनस्पतीन् वनस्पतिगुम्रनु अन्वित्यनु ये वा अवटेषु शेरते तेभ्यः सर्पेभ्यो नमः नम इति नमः। ध्रुवासि असि धरुणा स्तृता अस्तृता विश्वकर्मणा सुकृता विश्वकर्मणेति विश्वकर्मणा सुकृतेति सुकृता। माता त्वा समुद्रः समुद्र उद्वधीद् वधीन्मा मा सुपर्णः सुपर्णो व्यथमाना सुपर्ण इति सुपर्णः अव्यथमाना पृथिवीं दृगुंहेति दृगुंहा प्रजापतिस्त्वा प्रजापतिरिति प्रजापतिः त्वा साधयतु पृथिव्याः पृष्ठे व्यजस्वतीं प्रथस्वतीं प्रथोऽसि असि पृथिव्यसि असि भूः भूरसि असि भूमिः भूमिरसि अस्य अदितिरसि असि विश्वधायाः विश्वधाया इति विश्वधायाः विश्वस्य भुवनस्य धर्त्री पृथिवीं यच्छ पृथिवीं दृगुंहा पृथिवीं मा हिगुंसीर्विश्वस्मै प्राणाय पानाय प्राणायेति प्राणाय अपानाय व्यानाय अपानायेत्यपानाय व्यानायोदानाय व्यानायेति विअनाय उदानाय प्रतिष्ठायै उदानायेत्युत अनाय प्रतिष्ठायै चरित्राय। प्रतिष्ठाया इति प्रतिष्ठायै चरित्रायाग्निः अग्निस्त्वा त्वाभि अभिपातु पातु मह्या मह्या स्वस्या स्वस्या छर्दिषा छर्दिषा शन्तमेन शन्तमेन तया शन्तमेनेति शन्तमेन तया देवतया देवतयाङ्गिरस्वत् अङ्गिरस्वति ध्रुवा ध्रुवा सीदा सीदेति सीदा काण्डात् काण्डात् प्ररोहन्ति काण्डात् काण्डादिति काण्डात् काण्डात् प्ररोहन्ति परुषः परुषः प्ररोहन्तीति प्ररोहन्ति परुषः परुषः परि परुषः परुष इति परुषः परुषः परीति परि एवानः नो दूर्वे दूर्वे प्रतनु तनु सहस्रेण सहस्रेण शतेन शतेन च चेति च या शतेन शतेन प्रतनोषि प्रतनोषि सहस्रेण प्रतनोषीति प्रतनोषि सहस्रेण विरोहसि विरोहसीति विरोहसि तस्यास्ते ते देवी देवीष्टके इष्टके विधेम विधेम हविषा हविषा भयम् भयमिति भयम् अषाढासि असि सहमाना सहमाना सहस्वा सहस्वारातीः अरातीः सहस्वा सहस्वारातीयतः अरातीयतः सहस्वा सहस्वपृतनाः पृतनाः सहस्वा सहस्वपृतन्यतः पृतन्यत इति पृतन्यतः सहस्रवीर्यासि सहस्रवीर्येति सहस्रवीर्या असि सा मा जिन्व जिन्वेति जिन्व मधुवाताः वाता ऋतायते ऋतायते मधु ऋतायत इत्युर्तायते मधु क्षरन्ति क्षरन्ति सिन्धवः सिन्धव इति सिन्धवः माध्वीर्नः नः सन्तु सन्तोषधीः ओषधीरित्योषधीः मधु नक्तम् नक्तमुत उतोषसि उषसि मधुमत् मधुमत् पार्थिवम् मधुमदिति मधुमत् पार्थिवगुं रजः रज इति रजः मधुद्यौः द्यौरस्तु अस्तु नः नः पिता पितेति पिता मधुमान्नः मधुमानिति मधुमान् नो वनस्पतिः वनस्पतिर्मधुमान् मधुमागुं अस्तु मधुमानिति मधुमानो अस्तु सूर्यः सूर्य इति सूर्यः माध्वीर्गावः गावो भवन्तु भवन्तु नः न इति नः महीद्यौः द्यौः पृथिवी पृथिवी च नः न इमम् इमं यज्ञम् यज्ञम् मिमिक्षताम् मिमिक्षतामिति मिमिक्षताम् पिपृदान्नः नो भरीमभिः भरीमभिरिति भरीमभिः मद्विष्णोः विष्णोः परमम्। परमं पदं पदं सदा सदा पश्यन्ति पश्यन्ति सूरयः सूरय इति सूरयः दिवीव इव चक्षुः चक्षुराततम् आततमित्याततम् ध्रुवासि असि पृथिवी पृथिवी सहस्व सहस्व पृतन्यतः पृतन्यत इति पृतन्यतः स्योता देवेभिः देवेभिरमृतेन अमृतेन आगाः अगा इत्यगाः यास्ते ते अग्ने अग्ने सूर्ये सूर्ये रुचः रुच उद्यतः उद्यतो दिवम् उद्यत इत्युद्यतः दिवमातन्वन्ति आतन्वन्ति रश्मिभिः आतन्वन्तीत्याह तन्वन्ति रश्मिभिरिति रश्मिभिः ताभिः सर्वाभिः सर्वाभिरुचे रुचे जनाय जनाय नः नस्कृधि कृधीति कृधि यावः वो देवाः देवाः सूर्ये सूर्ये रुचः रुचौ गोषु गोष्वेषु अश्वेषु याः या रुचः रुच इति रुचः इन्द्राग्नीताभिः इन्द्राग्नी इतीन्द्राग्निः ताभिः सर्वाभिः सर्वाभिरुचम् रुचन्नः नो धत्त धत्त बृहस्पते बृहस्पत इति बृहस्पते विराज्योतिः विराडिति विराट् ज्योतिरधारयत् अधारयत् सम्राट् सम्राट् ज्योतिः सम्राडिति सम्राट् ज्योतिरधारयत् अधारयत् स्वराट् स्वराट् ज्योतिः स्वराडिति स्वराट् ज्योतिरधारयत् अधारयदित्यधारयत् अग्ने युक्ष्व युक्ष्वा हि ये तव तवाश्वासः अश्वासो देव देव साधवः साधव इति साधवः परं वहन्ति वहन्त्याशवः आशव इत्याशवः युक्ष्वा हि देवहूतमान् देवहूतमागुम् अश्वान् देवहूतमानिति देवहूतमान् अश्वागुम् अग्ने अग्ने रथीः रथीरिव इवेतीव निहोता होता पूर्व्यः पूर्व्यः सदः सद इति सदः द्रप्सश्च स्कन्द च स्कन्द पृथिवीम् पृथिवीमनु अनुद्याम् द्यामिमम् इमम् च योनिम् योनिमसतः अनुयः यश्च च पूर्वः पूर्व इति पूर्वः तृतीयं योनिम् योनिमनु अनुसञ्चरन्तम् सञ्चरन्तम् द्रप्सम् सञ्चरन्तमिति सञ्चरन्तम् द्रप्सं जुहोमि जुहोम्यनु अनुसप्त सप्त होत्राः होत्रा इति होत्राः अभूदिदम् इदं विश्वस्य विश्वस्य भुवनस्य भुवनस्य वाजिनम् वाजिनमग्नेः अग्नेर्वैश्वानरस्य वैश्वानरस्य च चेति च अग्निर्ज्योतिषा ज्योतिषा ज्योतिष्मान् ज्योतिष्मान् रुक्मः रुक्मो वर्चसा वर्चसा वर्चस्वान् वर्चस्वानिति वर्चस्वान् ऋचे त्वा त्वा रुचे रुचे त्वा त्वा समित् इत्स्रवन्ति स्रवन्ति सरितः सरितो न धेनाः धेना इति धेनाः अन्तर्हृदा हृदा मनसा मनसा पूयमानाः पूयमाना इति पूयमानाः घृतस्य धाराः धारा अभिचाकशीमि चाकशीमीति चाकशीमि हिरण्ययो वेतसः वेतसो मध्ये मध्य आसाम् आसामित्यासाम् तस्मिन् सुपर्णः सुपर्णो मधुकृत् सुपर्ण इति सुपर्णः मधुकृत्कुलायी मधुकृदिति मधुकृत् कुलायी भजन् भजन्नास्ते आस्ते मधुदेवताभ्यः देवताभ्य इति देवताभ्यः तस्यासदे आसदे हरयः हरयः सप्त सप्त तीरे तीरे स्वधां स्वधां दुहानाः स्वधामिति स्वधां दुहाना अमृतस्य अमृतस्य धारां धारामिति धाराम् आदित्यं गर्भं गर्भं पयसा पयसा समञ्जन् समञ्जन् सहस्रस्य समञ्जन्निति अञ्जन् सहस्रस्य प्रतिमां प्रतिमां विश्वरूपम् प्रतिमामिति प्रतिमां विश्वरूपमिति विश्वरूपम् परिवृन्धि वृन्धि हरसा हरसा माभि अभिवृक्षः वृक्षः शतायुषम् शतायुषम् कृणुहि शतायुषमिति शता आयुषम् कृणुहि चीयमानः चीयमान इति चीयमानः इमं मा हिगुंसीः हिगुंसीर्द्विपादम् द्विपादम् पशूनाम् द्विपादमिति द्विपादम् पशूनागुं सहस्राक्ष सहस्राक्षमेधे सहस्राक्षेति सहस्राक्ष मेध आचीयमानः चीयमान इति चीयमानः मयुमारण्यम् आरण्यमनु अनुते ते दिशामि दिशामि तेन तेन चिन्वानः चिन्वानस्तनुवः तनुगोनि निशीता सीदेति सीता वातस्य ध्राजिम् ध्राजिम् वरुणस्य वरुणस्य नाभिम् नाभिमश्वम् अश्वम् जज्ञानम् जज्ञानगुं शरीरस्य शरीरस्य मध्ये मध्य इति मध्ये शिशुर्नदीनाम् नदीनागुं हरिम् हरिमद्रिबुद्धम् अद्रिबुद्धमग्ने अद्रिबुद्धमित्यद्रिबुद्धम् अग्रे मा हिगुंसीः हिगुंसीः परमे परमे व्योमन् व्योमन्निति ओमन् इमं मा हिगुंसीः हिगुंसीरेकशफम् एकशफम् पशूनाम्। एकशफमित्येकशफम्। पशूनाम् कनिक्रदम् कनिक्रदम् वाजिनम् वाजिनम् वाजिनेषु वाजिनेष्विति वाजिनेषु। गौरमारण्यम् आरण्यमनु अनुते ते दिशामि दिशामि तेन चिन्वानः चिन्वानस्तनुवः तनुवो निषीद सीदेति सीद। अजस्रमिन्दुम् इन्दुमरुषम् अरुषम् भुरण्यम् भुरण्युमग्निम् अग्निमीडे ईडे पूर्वजित्तौ नमोभिः पूर्वजित्ताविति पूर्वाजितौ नमोभिरिति नमःभिः। सपर्वभिः पर्वभिर्ऋदुषः पर्वभिरिति पर्वाभिः ऋदुषः कल्पमानः ऋदुष इत्युर्दुषः कल्पमानो गाम् गाम् मा हिगुंसीः हिगुंसीरदितिम् अदितिम् विराजम् विराजमिति विराजम्। इमगुं समुद्रम् समुद्रगुं शतधारम् शतधारमुत्सम् शतधारमिति शताधारम् उत्सं यच्यमानम् यच्यमानम् भुवनस्य यच्यमानमिति अच्यमानम् भुवनस्य मध्ये मध्य इति मध्ये। घृतं दुहाना दुहानामदितिम् अदितिं जनाय जनायाग्ने अग्ने मा हिगुंसीः हिगुंसीः परमे परमे व्योमन् व्योमन्निति ओमन्। गमयमारण्यम् आरण्यमनु अनुते ते दिशामि दिशामि तेन चिन्वानः चिन्वानस्तनुवः तनुवो निषीद सीदेति सीद। वरुत्रिन्त्वष्टुः त्वष्टुर्वरुणस्य वरुणस्य नाभिम् नाभिमविम् अविम् यज्ञानाम् यज्ञानागो रजसः रजसः परस्मात् परस्मादिति परस्मात्। महीगुं साहस्रीम् साहस्रीमसुरस्य असुरस्य मायाम् मायामग्ने अग्ने मा हिगुंसीः हिगुंसीः परमे परमे व्योमन् व्योमन्निति ओमन्। इमामोर्णायम् ऊर्णायम् वरुणस्य वरुणस्य मायाम् मायाम् त्वचम् त्वचम् पशूनाम् पशूनाम् चतुष्पदाम् द्विपदाम् चतुष्पदाम् द्विपदामिति द्विपदाम् चतुष्पदामिति चतुःपदाम्। त्वष्टुः प्रजानाम् प्रजानाम् प्रथमम् प्रजानामिति प्रजानाम् प्रथमम् जनित्रम् जनित्रमग्ने अग्ने मा हिगुंसीः हिगुंसीः परमे परमे व्योमन् व्योमन्निति ओमन्। उष्ट्रमारण्यम् आरण्यमनु अनुते ते दिशामि दिशामि तेन चिन्वानः चिन्वानस्तनुवः तनुवो निषीद सीदेति सीद। यो अग्निः अग्निरग्नेः। अग्नेस्तपसः तपसोऽधि अधिजातः जातः शोचात् शोचात् पृथिव्याः पृथिव्या उत उत वा दिवः दिवस्परि परीति परि येन प्रजाः प्रजा विश्वकर्मा प्रजा इति प्रजाः विश्वकर्मा व्यानट् विश्वकर्मेति विश्वकर्मा व्यानट्तम् व्यानडिति व्यानट् तमग्ने अग्ने हेडः हेडः परि परिते ते वृणक्तु वृणक्त्विति वृणक्तु अजाहि ह्यग्नेः अग्नेरजनिष्ट अजनिष्ट गर्भाः गर्भात् सा वै वा अपश्यत् अपश्यज्जनितारम् जनितारमग्रे अग्र इत्यग्रे तया रोहम् रोहमायन् आयन्नुप उपमेध्यासः मेध्यासस्तया तया देवाः देवा देवताम् देवतामग्रे अग्र आयन् आयन्नित्यायन् शरभमारण्यम् आरण्यमनु अनुते ते दिशामि दिशामि तेन तेन चिन्वानः चिन्वानस्तनुवः तनुवो निषीद सीदेति सीद क्षत्रस्य राजा वरुणोऽधिराजः नक्षत्राणागुंशदभिषग्वसिष्ठः तौ देवेभ्यः कृणुतो दीर्घमायुः शतगु सहस्राभेषजानि धत्तः यज्ञन्नो राजा वरुण उपयातु तन्नो विश्वे अभिसंयन्तु देवाः तन्नो नक्षत्रगुं शतभिषग्जुषाणम् दीर्घमायुः प्रतिरद्भेषजानि श्रियः कल्याण निधये निधयेऽर्थिनाम् श्रीवेङ्कटनिवासाय श्रीनिवासाय।